गुड इवनिंग स्टूडेंट्स। तो पूर्व क्लास रे हम डिस्कशन कर सारी से जो ग्रुप ए रो जहाँ भी किसी क्वेश्चन थिला मार्क्स के 10 रो ठीक अछि मार्क्स के 9 रो भी सब जाक पिला हमर कंप्लीट ऑलरेडी हे सारी छी ना मार्क्स 9 रो पिले जो थिला कोन ग्रुप ए बी सी डी से पूरा पूरी कंप्लीट हे जाई छी। वर्तमान पिला हम ए वीडियो रे तो ग्रुप सॉरी जो कहार पिले मार्क्स के 10 रो ग्रुप बी ग्रुप सी आ ग्रुप डी जेतो जाक लॉन्ग क्वेश्चन अछि तो सेतो पिला माने भलो से डिस्कशन करबा हैला। ताले पिले चलो ताले पिले ग्रुप बी रे पिले प्रथम क्वेश्चन थिला कि मूर्खस्य लक्षणम किम। ताले पिले मूर्खर ना से जो विद्रोह नीति रे पिले अनेक प्रकार लक्षण सब अछि तेबे से सब लक्षण पिले एठारे वर्णना कराय छै जेमति कि असुरतः समुन्नद्धः दरिद्रश्च महामनः अकर्मणा अर्थान प्रेप्सुः च नरः मूर्खः भवति। औ यः स्वम अर्थम परित्यज्य परार्थम अनुतिष्ठति यश्च मित्रार्थे मिथ्या आचरति सः मूर्खः भवति। पुनश्च यः अकामान् कामयति कामयानान् परित्यजेत् यश्च बलवन्तं द्वेष्टि सः मूर्खः भवति। औ यः अमित्रं मित्रं कुरुते मित्रं द्वेष्टि हिनस्ति च दुष्टं कर्म च आरभते सः मूर्खः भवति। औ यः कृत्यानि संसारयति सर्वत्र विचिकित्सते क्षिप्रार्थे चिरं करोति सः मूर्खः भवति। यः अनाहूतः प्रविशति अपृष्टः बहुभाषते अविश्वस्ते विश्वसिति सः मूर्खः भवति। यः नरः स्वयं तथा वर्तमानः दोषेण परं क्षिपति अनिशानः क्रुध्यति च सः मूर्खः भवति। औ यः आत्मनः बलम् अज्ञाय नैष्कर्म्यात् धर्मार्थ परिवर्जितम् अलभ्यम इच्छन वर्तते सः मूर्खः भवति हैला। तो एति लिखियो पिले ये हला मूर्खर लक्षण। तापरे सेकंड क्वेश्चन देथिला कीदृशेषु स्थानेषु वासं न कुर्यात् तले यस्मिन् देशे सम्मानः नास्ति वृत्तिः नास्ति बान्धवः नास्ति विद्यागमः नास्ति सॉरी एठी पिले विसर्ग भूल रही जायछि विसर्ग दबने नास्ति पिले विसर्ग नहीं तत्र वासं न कुर्यात् यथा चाणक्यस्य भाषया यस्मिन् देशे न सम्मानो न वृत्तिर्न च बान्धवः न च विद्यागमोऽप्यस्ति वासं तत्र न कारयेत्। यत्र धनिकः श्रोत्रियः राजा नदी वैद्यः इति पञ्च न विद्यन्ते तत्रापि वासं न कुर्यात् यथा चाणक्यस्य भाषया धनिकः श्रोत्रियः राजा नदी वैद्यस्तु पञ्चमः पंच यत्र न विद्यन्ते न तत्र दिवसं वसेत् हैला। तले हे जो पिले तापर नेक्स्ट क्वेश्चन देखिया सी हे पिले कि गीतिकाव्यस्य वैशिष्ट्यं वर्णयत। तले पिले गीतिकाव्यं खण्डकाव्यस्य अपरं नाम वर्तते। अस्य गीतिकाव्यस्य वैशिष्ट्यानि यथा संवेदनशीलता आत्मनिष्ठता शृंगारिकता संगीतात्मकता भावातिरेकता रसात्मकता सरलता काव्यगुण प्रधानता संक्षिप्तता निरपेक्षता जीवनस्य वास्तविकता कल्पना स्वच्छंदता सहजान्तः प्रेरणा एते गुणाः गीतिकाव्येषु विद्यन्ते। एतदर्थं सहृदय समाजे गीतिकाव्यस्य लोकप्रियता वर्तते। बस एति लिखियो गीतिकाव्यर वैशिष्ट्य प्रसंगरे। तापर पिले परवर्ती प्रश्न अछि कि कथं त्रैलोक्यस्यापि प्रभुत्वं चित्रग्रीवाय युज्यते इति वर्णयत। ते प्रश्न पिले हितोपदेशरु आछि कोन कहउचंदी कि कपोत राजस्य चित्रग्रीवस्य वचनं न श्रुत्वा कपोताः पाशबद्धाः अभवन् पुनः सर्वे मिलित्वा मूषिकराजस्य हिरण्यकस्य समीपं गतवन्तः। हिरण्यकः यदा चित्रग्रीवस्य बन्धनं छेतुम् उद्यतः अभवत् तदा चित्रग्रीवः तं निवारितवान् तथा उक्तवान् आदौ मदाश्रितानां बन्धनं छिन्धि ततः मम पाशं छेत्स्यति। परन्तु हिरण्यकः उक्तवान् आपदर्थे धनं रक्षे दारान् रक्षे धनैरपि आत्मानं सततं रक्षे दारैरपि धनैरपि। किन्तु चित्रग्रीवः उक्तवान् जाति द्रव्य गुणानां च साम्यम् एषं मया सह मत्प्रभुत्व फलं ब्रूहि कदा किं तद् भविष्यति। तर्हि चित्रग्रीवस्य एतादृशं वचनं श्रुत्वा हिरण्यकः उक्तवान् साधु मित्र साधु अनेन आश्रित वात्सल्येन त्रैलोक्यस्य अपि प्रभुत्वं त्वयि युज्यते हैला। तापर पिले ग्रुप सी पढ़े आसीबो। तबे ग्रुप सी रे पिले प्रथम प्रश्न अछि पंडितस्य किम लक्षणं विशदयत। ताले आत्मज्ञानं समारंभः तितिक्षा धर्मनित्यता
अर्थात यम न अपकर्षन्ति सह पंडितः भवति है आउ कौन कहुई ना यह प्रशस्तानि निसेवते निंदितानि न सेवते सह पंडितः भवति आउ अनास्तिकः श्रद्धानः पंडितः भवति आउ कौन कहुई ना क्रोधः हर्षः दर्पः श्रीः स्तंभः मान्यमानिता यम अर्थात न अपकर्षन्ति सह पंडितः भवति। ठीक अछि अपले यस्य कृत्यम मंत्रम मंत्रितं वा परे न जानन्ति कृतम एव अस्य जानन्ति सह पंडितः भवति। ठीक अछि आउ यस्य कृत्यम शीतम उष्णम भयम रतिः समृद्धिः असमृद्धिः वा न विज्ञान्ति सह पंडितः भवति। आउ यस्य संसारिणी प्रज्ञा धर्मार्थौ अनुवर्तते यः कामात् अर्थं वृणोति सह पंडितः भवति। आउ ये यथाशक्ति चिकीर्षन्ते यथाशक्ति च कुर्वते न किंचित अवमन्यन्ते ते पंडिताः भवन्ति। आउ यः क्षिप्रं विजानाति चिरं शृणोति विज्ञाय च अर्थं भजते कामान न असंस्पृष्टः असंपृष्टः परार्थे न विपयुक्ते सह पंडितः भवति। आउ जे अप्राप्यं न अभिवाञ्छन्ति नष्टं शोचितुं न इच्छन्ति आपत्सु च न मुह्यन्ति ते पंडिताः भवन्ति। और यह निश्चित्य प्रक्रमते कर्मणः न अन्तः वसति अबन्ध्यकालः वस्यात्मा च सह पंडितः भवति। और ये आर्यकर्मणि रज्यन्ते भूतिकर्माणि कुर्वते हितं न अभ्यसूयन्ति ते पंडिताः भवन्ति। और यह आत्मसम्माने न हृष्यति अवमानेन न तप्यते गांगः हृदः इव अक्षोभ्यः सह पंडितः भवति। और यह सर्वभूतानां तत्त्वज्ञः सर्वकर्मणां योगज्ञः मनुष्याणां उपायज्ञः सह पंडितः भवति। तो नेक्स्ट क्वेश्चन अच्छी कि चाणक्य नीते द्वितीय एककस्य सारं लिखत। तले चाणक्य नीते द्वितीय एकके सामाजिक जनस्य जीवन यात्रा कीदृशी भवेत् तदेव निरूपितं। कुत्र न बसेत् कैसा मित्रतां न कुर्यात् विभिन्नानां भूत्य बन्धुमित्रस्त्रीणां परीक्षार्थं कीदृशाः नियमाः भवन्ति तत् सर्वम् अस्मिन् एकके वर्णितम्। ताहले यत्र लोकयात्रा भयं लज्जा दाक्षिण्यं त्यागशीलता च एतानि पञ्च न विद्यन्ते तत्र संगतिं न कुर्यात्। औ प्रेषणे भृत्या न जानीयात् बान्धवान् व्यसनागमे आपत्तिकाले सुमित्रं च जानीयात् और विभवक्षये भार्यां च जानीयात्। और यह आतुरे व्यसने प्राप्ते दुर्भिक्षे शत्रुसंकटे राजद्वारे श्मशाने च तिष्ठति सह बान्धवः भवति। और यह ध्रुवाणि परित्यज्य अध्रुवं परिसेवते तस्य ध्रुवाणि नश्यन्ति और अध्रुवम् अवश्यं नष्टम् एव च। ठीक है और प्राज्ञः निरूपाम् अपि कुलजां कन्यकां वरयेते रूपवतीं नीचस्य न विवाहः सदृशे कुले भवेत्। और नदीनां शस्त्रपाणीनां नखीनां तथा शृंगीणां स्त्रीषु राजकुलेषु च विश्वासः नैव कर्तव्यः। और विषात् अपि अमृतं ग्राह्यम् अमेध्यात् अपि काञ्चनं नीचात् अपि उत्तमां विद्यां दुष्कुलात् अपि स्त्रीरत्नं ग्राह्यम्। और स्त्रीणाम् आहारे द्विगुणः लज्जा चापि चतुर्गुणा साहसं च षड्गुणम् एवं कामः च अष्टगुणः स्मृतः। तेज यह सब विषय पे वर्णना कराई कहार ना चाणक्य नीति पिले द्वितीय एककरे। तापर परवर्ती प्रश्न अच्छी कि नीतिशतक से सामान्य परिचय दीयताम। नीतिशतकं भर्तृहरेः शतकत्रयेषु अन्यतमं नाम्ना एव ज्ञायते अत्र नीति प्रदर्शन परकाः शताधिकाः श्लोकाः सन्ति। और नीतिशतके नीति रीति सदाचार धैर्य शौर्य साहस औदार्य परोपकारादि अनेक सदुपदेश संभृतानि पद्यानि सुललित मधुर भाषया विभूषितानि सन्ति। और नीतिशतके विषय दृष्टिया 10 पद्धतयः सन्ति यथा कर्म पद्धति मूर्ख पद्धति विद्वत् पद्धति मानशौर्य पद्धति अर्थ पद्धति दुर्जन पद्धति सुजन पद्धति परोपकार पद्धति धैर्य पद्धति और दैव पद्धति। और नीतिशतकस्य सूक्तयः हृदयंगमत्वात् प्रायशः संस्कृत जगति प्रचलिताः मुखरिताः च सन्ति। तद यथा काश्चन सूक्तयः दिग्दर्शनार्थं जेमति कि प्ले किछि सूक्त एठी कुहा जायछि कि विभूषणं मौनम पंडितानां मूर्खस्य नास्ति औषधं सत्संगति कथय किं न करोति पुंसां
विद्या विहीनः पशुः। हाँ सेमती बागभूषणं भूषणं सेवा धर्म परम गहन नाम योगिनाम अपि अगम्यः मनस्वी कार्यार्थी न गणयति दुःखं न च सुखं शीलं परम भूषणं न्यायात् पथ प्रविचलन्ति पदं न धीरः विधिरह बलवत् विधिरह बलवान् नीति मे मतिः नीतिशतके जीवनस्य वास्तविकता दृश्यते अत्र नैतिक सिद्धान्तानां वर्णनं महाकविना सहजतया कृतम् अस्ति। ठीक है ये थिला नीति शतकर सामान्य परिचय। तापरे परवर्ती पिले प्रश्न देछि कि मित्रलाभ इति नामकरणस्य याथार्थ्यं हितोपदेशानुसारेण सोदाहरणं प्रतिपादयत कि मित्रलाभः नाम मित्रस्य लाभः सम्प्राप्तिः वा तर्हि मित्रस्य लाभः चयनं ज्ञानपूर्णरीत्या भवेत् तर्हि हितोपदेशस्य अस्मिन् प्रकरणे नवगल्पाः सन्ति तथा नैके अवान्तरगल्पाः सन्ति। मुख्यगल्पः काक मूषिक कच्छप मृगैः सह सम्बन्धितः भवति। चित्रग्रीवस्य गल्पः अपि मित्रलाभस्य प्रसिद्धः गल्पः वर्तते। लघुपतनकः काकः चित्रग्रीवस्य हिरण्यकस्य मित्रतां दृष्ट्वा प्रभावितः अभवत् तर्हि सः हिरण्यकस्य मित्रताम् इष्टवान् एतेन अपि मित्रलाभस्य नामकरणस्य याथार्थ्यं प्रतिपादितम्। अत्र व्याघ्रपथिकयोः अपि गल्पः उपलभ्यते। अस्य गल्पस्य माध्यमेन विश्वास अविश्वासयोः परीक्षा अभवत्। अत्र अपरः एकः गल्पः सुबुद्धिनाम्ना काकेन चित्रांगदनाम्ना मृगेन तथा क्षुद्रबुद्धिनाम्ना शृगालेन सम्बन्धितः वर्तते। अस्मात् गल्पात् इयं सूचना लभ्यते यत् मित्रस्य वचनं श्रोतव्यम् अज्ञातकुलशीलस्य उपरि विश्वासः नैव कर्तव्यः। पुनश्च अपरः एकः गल्पः अन्धगृध्र बिडाल पक्षिणाम् उपरि वर्तते। अपरः एकः वृद्धस्य तथा तस्य युवती भार्यायाः उपरि वर्तते। एवं प्रकारेण अस्मिन् प्रकरणे याः कथाः वर्तन्ते ताः कथाः मित्राणां चयनेन तथा मित्राणां विश्वासेन अविश्वासनेन सह सम्बन्धिताः वर्तन्ते। मित्रस्य लाभः तु यदा कदा तु भविष्यति परन्तु सनमित्रस्य लाभः अति कष्टेन भवति। एवं प्रकारेण मित्रलाभः इति नामकरणस्य याथार्थ्यं सिद्ध्यति। तेबे ये थिला पिले ग्रुप सी रा किछि प्रश्न। तापर किछि प्रश्न अछि ग्रुप डी रा पिले। तेबे ग्रुप डी रा पिले प्रथम प्रश्न दैछि कि विदुर नीतेः रचयितुः परिचयः प्रदीयताम्। ताहले विदुर नीतेः महाभारतस्य चतुर्थ पर्वणः उद्योग पर्वणः अंतर्गता और महाभारतस्य रचयिता भवति महर्षि व्यासदेवः। ताहले विदुर नीतिः महाभारतस्य अंतर्गतत्वात् विदुर नीतेः रचयिता अपि महर्षि व्यासदेवः भवति। व्यासस्य जन्मादि विषये बहुविधा किंवदन्ति श्रूयते। वेदानां यथा यथं विभाजनात् सः वेदव्यासरूपेण प्रसिद्धः। व्यासदेवस्य पितुः नाम पराशरमुनिः मातुः नाम सत्यवती पितामहस्य नाम महर्षिः वसिष्ठः प्रपितामहस्य नाम च शक्तिः ब्रह्मविशुकदेवः तस्य पुत्रः आसीत् तस्मात् उच्यते व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिम् अष्टादश पुराणानि कृत्वा सत्यवती सुतः पश्चात् भारतमाख्यानं चक्रे तत् उपबृंहितम्। यदा स्त्री शूद्रादयः वेदपठनात् वञ्चिताः आसन् तदा महर्षिः व्यासदेवः तेषां स्त्रीशूद्रादीनां चतुर्वर्गफलप्राप्त्यर्थं महाभारतमिदं विरचितवान्। तथा च उक्तं भारतव्यपदेशेन यम्नायाथश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्यत। तापरे व्यासदेवस्य नामान्तरं भवति कृष्णद्वैपायनः यतोहि तस्य वर्णः कृष्णत्वात् सः कृष्णनाम्ना परिचितः आसीत्। जन्मनः अनन्तरं तस्य अविवाहिता माता सत्यवती तम् एकस्मिन् द्वीपे परित्यक्तवती तस्मात् तस्य नाम कृष्णद्वैपायनः आसीत्। सर्वेषां वेदानां संकलनत्वात् सः वेदव्यासरूपेण अपि परिचितः आसीत्। व्यासदेवः अष्टादश उपपुराणानां महाभारतस्य च रचयिता आसीत्। सः 3 वर्षैः महाभारतस्य रचनां कृतवान्। यथा 3 वर्षे सदुत्थाये कृष्णद्वैपायनो मुनिः महाभारतमाख्यानं कृतवान् इदमुत्तमम्। कृष्णद्वैपायनः व्यासः परमयोगी धीमान् क्रान्तदर्शी च आसीत्।
आलोचकैः सह ब्रह्मा विष्णु महेश्वरैः सह तुल्यते यथा अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अभाललोचन शम्भुर्भगवान् बादरायणः व्यासदेवः बादरायणरूपेण अपि परिचितः हिमालयस्य बदरिकास्थाने तस्य आश्रमः आसीत् सः आश्रमः बदरिकाश्रमरूपेण परिचितः आउ हिरण्यक मृग ठीक अच्छे ये पिले प्रथम प्रश्न सेकेंड प्रश्न अच्छी हिरण्यक मृग शुकर जम्बुक कथा सारम लिखत एक्चुअली पिले प्रश्न अच्छी बोली मोर हिरण्यक बोली लिखी किंतु प्रश्न पिले एक्चुअली भूल ये हिरण्यक नुह ये हला पिले व्याध ठीक अच्छे एक्चुअली पिले हवा कथा कौन व्याध है तो व्याध मृग शुकर और जम्बुक कथार पिले सारांश लिखापी से कहते कि कल्याण है तार सारांश प्लेमतिका कि कल्याण कटक नामधेयम एकम नगरम आसीति तत्र भैरव नामधेयः एकः व्यातः न्यवसत सः मृगया प्रियः आसीति एकदा सः विन्ध्य पर्वतस्य अरण्यं गतवान् तत्र एकं मृगं हतवान् तं मृगं नीत्वा गृहं प्रति प्रस्थितवान् मार्गे सः एकं भयंकरं शुकरं दृष्टवान् मृगम् अधः संस्थाप्य शुकरं शरेण हतवान् सह सरेण पिला हवा एक्चुअली सरेण लिख दीजिए सरेण हाँ तो सह शुकरः भयंकर मेघगर्जनम इव गर्जनम कृत्वा व्याधस्य वृषणम आक्रान्तवान् व्याधः अधः पतितवान् शुकरः अपि परशुना छिन्नस्य वृक्षस्य उपरि पतितवान् वृक्षः व्याधस्य उपरि पतितवान् येन व्याधस्य मृत्युः अभवत् अस्मिन् भयंकरे अवसरे एकस्य सर्पस्य अपि मृत्युः अभवत् तदा दीर्घरवा नामधेयः एकः शृगालः खाद्यान्वेषणाय भ्रमति स्म सः एतान् व्याध सर्प शुकरान् दृष्ट्वा सन्तुष्टवान् सः चिन्तितवान् अहं भाग्यवान् अस्मि एतादृशं सुस्वादु भोजनं मम कृते प्रस्तुतं वर्तते अहं बहुकालपर्यन्तं खादिष्यामि व्याधस्य शरीरं मासं यावत् खादिष्यामि मृगशूकरयोः शरीरं मासद्वयं यावत् खादिष्यामि सर्पस्य शरीरं दिवसस्य भोजनं भविष्यति अतः अद्य प्रत्यञ्चायाः भक्षणं करिष्यामि अधुना अहं बुभुक्षुः अस्मि आदौ स्वादुहीनं प्रत्यञ्चं खादामि यदा सः जम्बुकः तत् खादितुं चेष्टते तदा प्रत्यञ्चा स्वस्थानात् भ्रष्टा तस्य वक्षस्थले संलग्ना एवं तस्य मृत्युः पिले अभवत् अतः उच्यते लोभः विनाशस्य कारणम् और मध्य कहुए कि अचिंतितानि दुःखानि यथैव आयान्ति देहिनां सुखान्यपि तथा मन्ये दैवमात्रा अतिरिच्यते और पिले कहुए कि यत् ददाति यत् अश्नाति तत एव धनिनः धनम् अन्ये मृतस्य दारैः अपि धनैः अपि क्रीडन्ति हाँ तो से कहुए यद ददाति यदस्नाति तदेव धनिनो धनम अन्ये मृतस्य क्रीडन्ति दारैरपि धनैरपि अतः परस्मै दातव्यं सुस्मै च व्ययं कर्तव्यं यतः उच्यते यद ददासि विशिष्टेभ्यो यच्च अस्नासि दिने दिने तत्तो वित्तमहं मन्ये शेषः कस्यापि रक्षसि ठीक अच्छे तेज ये भाव में आम पे जो मास्क 10 थी पूरापूरी कंप्लीट है तेज आउ गोटे भिडियो पे मैंने मास्क 11 भी जहाँ भी क्वेश्चन है ताकू डिस्कसन करवा आ पे मास्क 12 सारिबा ठीक अच्छे 20 तारीख पूर्व सब किसी सरीज कहीं व्यस्त हेनी है तो सब जाक पे क्वेश्चन आंसर तुम पे मिलଯିव है तो आज पे थैंक यू।